अथैकपञ्चाशः सर्गः। इत्युक्त्वा हनुमांस्तत्र चीरकृष्णाजिनाम्बराम् अब्रवीत्ताम् महाभागाम् तापसीम् धर्मचारिणीम्। इदम् प्रविष्टाः सहसा बिलम् तिमिरसंवृतम् क्षुत्पिपासा परिश्रान्ताः परिखिन्नाश्च सर्वशः। महद्धरण्या विवरम् प्रविष्टाः स्म पिपासिताः। इमाम् स्त्वेवम् विधान् भावान् विविधानद्भुतोपमान् दृष्ट्वा वयम् प्रव्यथिताः सम्भ्रान्ता नष्टचेतसः। कस्यैते काञ्चना वृक्षास्तरुणादित्यसन्निभाः शुचीन्यभ्यवहाराणि मूलानि च फलानि च काञ्चनानि विमानानि राजतानि गृहाणि च तपनीयगवाक्षाणि मणिजालावृतानि च पुष्पिताः फलवन्तश्च पुण्याः सुरभिगन्धयः। इमे जाम्बूनदमयाः पादपाः कस्य तेजसा काञ्चनानि च पद्मानि जातानि विमले जले। कथम् मत्स्याश्च सौवर्णा दृश्यन्ते सह कच्छपैः आत्मनस्त्वनुभावाद्वा कस्य वै तत्तपोबलम् अजानताम् नः सर्वेषाम् सर्वमाख्यातुमर्हसि। एवमुक्ता हनुमता तापसी धर्मचारिणी प्रत्युवाच हनूमन्तम् सर्वभूतहिते रता। मयो नाम महातेजा मायावी वानरर्षभा तेनेदम् निर्मितम् सर्वम् मायया काञ्चनम् वनम्। पुरा दानवमुख्यानाम् विश्वकर्मा बभूवः येनेदम् काञ्चनम् दिव्यम् निर्मितम् भवनोत्तमम्। स तु वर्षसहस्राणि तपस्तप्त्वा महद्वने पितामहाद्वरम् लेभे सर्वमौषनसन्धनम् विधाय सर्वम् बलवान् सर्वकामेश्वरस्तदा। उवास सुखितः कालम् कञ्चिदस्मिन्महावने तमप्सरसि हेमायाम् सक्तम् दानवपुङ्गवम् विक्रम्यैवाशनिम् गृह्य जघानेशः पुरन्दरः। इदम् च ब्रह्मणा दत्तम् हेमायै वनमुत्तमम् शाश्वतः कामभोगश्च गृहम् चेदम् हिरण्मयम्। दुहितामेरुसावर्णेरहम् तस्याः स्वयम् प्रभा इदम् रक्षामि भवनम् हेमाया वानरोत्तमा। मम प्रियसखी हेमा नृत्तगीतविशारदा तया दत्तवराचास्मि रक्षामि भवनम् महत्। किम् कार्यम् कस्य वा हेतोः कान्ताराणि प्रपद्यथ कथम् चेदम् वनम् दुर्गम् युष्माभिरुपलक्षितम् शुचीन्यभ्यवहाराणि मूलानि च फलानि च भुक्त्वा पीत्वा च पानीयम् सर्वम् मे वक्तुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 51 सर्गः।